अथ मुक्ता पद्धतिः। बद्धानां यत्र नित्यानां मुक्तानामीश्वरस्य च प्रत्यक्षं शेषशेषित्वं सा मे सिद्ध्यतु पादुका। बद्धानां यत्र नित्यानां मुक्तानामीश्वरस्य च प्रत्यक्षं शेषशेषित्वं सा मे सिद्ध्यतु पादुका। तव रङ्गधुरीन पादरक्षे विमला मौक्तिकपद्धतिर्विभाति। सुहृदि त्वयि साधितापवर्गैः समये सङ्क्रमितेव साधुकृत्या। शरणागतसस्यमालिनीयं तव मुक्तामणिरश्मिनिर्झरौघैः ननु रङ्गधुरीन पादरक्षे जगति नित्यमदैव मातृकाभूत्। अधिविष्णुपदं परिस्फुरन्ति नवमुक्तामणिनिर्मलप्रकाशा। परिपुष्यसि मङ्गलानि पुंसां प्रतिपच्छन्द्रकलेव पादुके त्वं। निहिता नवमौक्तिकावलिस्त्वाम् अभितः काञ्चन पादुके मुरारेः। नखचन्द्रमसां पदाश्रितानां प्रतिमा चन्द्रपरम्परेव भाति। समुतामुपैति वपुषापि सदा भवदीयमौक्तिकमहश्चुरिता। हरिपादुके हरिपदोद्भवया कनकापगासुरपुरापगया। तव रङ्गचन्द्रतपनीय पादुके विमला समुद्वहति मौक्तिकावलिः। चरणारविन्दनखचन्द्रमण्डल प्रणयोपयातनवतारकारुचिम्। चन्द्रचूडमकुटेन लालिता चारुमौक्तिकमयूखभाण्डरा। रङ्गनाथपदपद्मसङ्गिनी लक्ष्यसे सुरधुनीव पादुके। ये भजन्ति भवतीं तवैव ते मौक्तिकद्युतिविकल्पगङ्गया। वर्धयन्ति मधुवैरिपादुके मौलिचन्द्रशकलस्य चन्द्रिकाम्। मुक्तामयूखैर्नियतं त्वदीयैः आपूरयिष्यन्नवतं स चन्द्रम्। बिभर्ति रङ्गेश्वरपादरक्षे देवो महान् दर्शितसन्नतिस्त्वाम्। परिष्कृता मौक्तिकरश्मिजालैः पदस्य गोत्री भवती मुरारेः। भवत्यनेकोर्मि समाकुलानां पुंसां तमः सागरपोतपात्री। रङ्गेशपाद प्रतिपन्नभोगां रत्नानुविद्धैर्महितां शिरोभिः। मुक्तावदातां मणिपादुके त्वां मूर्तिं भुजङ्गाधिपते प्रतीमः। मुकुन्दपादावनिमौक्तिकैस्ते ज्योत्स्नामयं विश्वमिदं दिवापि। वैमानिकानां न भजन्ति येन व्याकोचतामञ्जलिपद्मकोशाः। समाश्रितानामनघां विशुद्धिं त्रासव्यपायञ्च वितन्वति त्वं। सायुज्यमापादयसि स्वकीयैः मुक्ताफलैर्माधवपादुके नः। अवैमि पादावनिमौक्तिकानां कीर्णामुदग्रैकिरणप्ररोहैः। यात्रोत्सवार्थं विहितां मुरारेः अभङ्गुरामङ्कृरपालिकां त्वाम्। शिवत्वहेतुं सकलस्य जन्तोः स्रोतो विशेषैः सुभगामसङ्ख्यैः। मुक्तामयूखैः सुरसिन्धुमन्यां पुष्णासि रङ्गेश्वरपादुके त्वं। रङ्गेशयानस्य पदावनि त्वां लावण्यसिन्धो सविधे निषण्णां। परिस्फुरन् मौक्तिकजालदृश्यां प्रसूतिभिन्नां प्रतियन्ति शुक्तिम्। अवैमि रङ्गेश्वरपादरक्षे मुक्ताफलानि त्वयि निस्तुलानि। तेनैव कल्पान्तरतारकाणाम् उक्तानि बीजानि जगद्विधात्रा। विक्रम्यमाणमभवत् क्षणमन्तरिक्षम् मायाविना भगवता मणिपादरक्षे। व्योमापगा विपुलदुद्भुतदर्शनीयैः मुक्ताफलैस्तव शुभैः पुनरुक्ततारम्। लक्ष्मीविहाररसिकेन पदावनि त्वं रक्षाविधौ भगवता जगतो नियुक्ता। सत्वं तदर्हमिव दर्शयसि प्रभूतं मुक्तामयूखनिकरेण विसृत्वरेण। पादार्पणेन भवतीं प्रतिपद्यमाने श्रीरङ्गचन्द्रमसि सम्भृतमौक्तिकश्रीः। अङ्गीकरोषि चरणावनिकान्तिमग्र्याम् उद्भिद्यमान कुमुदेव कुमुद्वती त्वम्।
त्रय्यन्तहर्म्यतलवर्णसुधायितेन ज्योत्स्ना विकल्पितरुचा मणिपादुके त्वं मुक्तामयीमुरभिदङ्घ्रिसरोजभाजां वर्णेन ते शमयसीव सतामवर्णम् वैकुण्ठपादनखवासन एव नित्यं पादावनि प्रसुवते तव मौक्तिकानि अच्छिन्नतापशमनाय समाश्रितानाम् आलोकमण्डलमिषादमृतप्रवाहम् रामानुवृत्तिजटिले भरतस्य मौलौ रङ्गाधिराजपदपङ्कजरक्षिणि त्वम् एकातपत्रितजगत्त्रितया द्वितीयं मुक्तांशुभिः कृतवते नवमातपत्रम् पादावनि स्फुटमयूकमधुप्रवाह मुग्धा परिस्फुरति मौक्तिकपद्धतिस्ते रूढस्य रङ्गपतिपादसरोजमध्ये रेखात्मनः सुरतरोरिव पुष्पपङ्क्तिः आम्रेडितैः पतनखेन्दुरुचा मनोज्ञैः मुक्तांशुभिर्मुरभिदो मणिपादुके त्वं स्वाभाविकीं सकलजन्तुषु सार्वभौमीं प्रायः प्रसक्तिममलां प्रकटीकरोषि निस्सीमपङ्कमलिनं हृदयं मदीयं नाथस्य रङ्गवसतेरधिरोढुमिच्छोः मातस्तवैव सहसा मणिपादरक्षे मुक्तांशवस्फटिकसौधतुलां नयन्ति श्यामातनोर्भगवतः प्रतिपन्नतारा त्वं चन्द्रिका विमलमौक्तिकदर्शनीया स्थाने तदेतदुभयं मणिपादरक्षे बोधं क्षणान्नयति बुद्धिकुमुद्वतीं नः उद्गाढपङ्कशमनैर्मणिपादरक्षे मुक्तांशुभिर्मुरबिदो नखरश्मिभिन्नैः चूडापदेषु निहिता त्रिदशेश्वराणां तीर्थोदकैः स्नपयसीव पदार्थिनस्तान् रङ्गेशपादनखचन्द्रसुधानुलेपं सम्प्राप्य सिद्धगुलिका इव तावकीनाः संसारसञ्ज्वरजुषां मणिपादरक्षे सञ्जीवनाय जगतां प्रभवन्ति मुक्ताः भावोत्तरैरधिगता भरतप्रधानैः प्रत्युक्तमौक्तिकमिषेण विकीर्णपुष्पा रङ्गेश्वरस्य नियतं त्वयि लास्यभाजो रङ्गस्थलीव ललिता मणिपादुके त्वं मन्ये मुकुन्दचरणावणिमौलिदेशे विन्यस्य देवि भवति विनतस्य शम्भोः आपादयन्त्यधिकृता प्रतिपन्नतारं चूडातुषारकिरणं तव मौक्तिकौघैः पद्मापतेर्विहरतः प्रियमाचरन्ति मुक्तामयूखनिवहैः पुरतो विकीर्णैः कन्दानि काञ्चनपदावणि पद्मिनीनां मन्ये विनिक्षिपसि मन्दिरदीर्घिकासु आशास्य नोणमनघां मणिपादरक्षे चन्द्रस्य वारिधिसुता सहजस्य वृद्धिं धात्री मुकुन्दपदयोरणपायिनीं त्वां ज्योत्स्ना समाश्रयति मौक्तिकपङ्क्तिलक्ष्यात् ये नाम केऽपि भवतीं विनयावनम्रैः उत्तंसयन्ति कृतिनः क्षणमुत्तमाङ्गैः रुच्छन्ति रङ्गनृपतेर्मणिपादरक्षे त्वन्मौक्तिकौघनियतामिह ते विशुद्धिम् अनुदिनललितानाम् अङ्गुलीपल्लवानां जनितमुकुलशोभे देवि मुक्ताफलैस्त्वं प्रकटयसि जनानां पादुके रङ्गभर्तुः पदसरसिजरेखा पाञ्चजन्यप्रसूतिं बलिविमथनवेला व्यापिनस्तस्य विष्णोः पदसरसिजमाध्वी पावनी देवि नूनं जननसमयलग्नां जाह्नवीतावकानां वहति चरणरक्षे वासनां मौक्तिकानां मधुरिपुपदमित्रैर्वैरमिन्दो सरोजैः शमयितुमिव तारा सेवमानाश्चिरं त्वां प्रचुरकिरणपूराः पादुके संश्रितानां कलिकलुषमशेषं क्षालयन्तीव मुक्ताः मुकुलितपरितापां प्राणिनां मौक्तिकैः स्वैः अमृतमिव दुहानाम् आद्रिये पादुके त्वां विशदर्पणपङ्क्तिर्यत्प्रभावेन मन्ये ललितनटनयोग्यं रङ्गमासीन्मुरारेः सकृदपि विनतानां त्रासमुन्मूलयन्तीं त्रिभुवनमहनीयां त्वामुपाश्रित्य नूनं न जहति निजकान्तिं पादुके रङ्गभर्तुः चरणनखमणीनां सन्निधौ मौक्तिकानि भुवनमिदमशेषं बिभ्रतो रङ्गभर्तुः
पदकमलमिदं ते पादुके धारयन्त्याः चिरविहरणखेदात् सम्भृतानां भजन्ति श्रमजलकणिकानां सम्पदं मौक्तिकानि प्रकटितयशसां ते पादुके रङ्गभर्तुः द्विगुणितनखचन्द्र ज्योतिषां मौक्तिकानां करणविलयवेला कातरस्यास्य जन्तोः शमयति परितापं शाश्वती चन्द्रिकेयम् दिव्यं धाम स्थिरमभियतां देवि मुक्तामणीनां मध्ये कश्चिद्भवति मधुजित् पादुके तावकानां न्यस्तो नित्यं निजगुणगणव्यक्तिहेतोर्भवत्याम् आत्मज्योतिःशमिततमसां योगिनामन्तरात्मा शुद्धे नित्यं स्थिरपरिणतां देवि विष्णोः पदे त्वाम् आस्थानीं ताममितविभवां पादुके तर्कयामि आलोकैस्वैर्भुवनमखिलं दीपवद्व्याप्य कामम् मुक्ता शुद्धिं यदुपसदनात् बिभ्रति त्रासहीनाः प्राप्ता शौरेश्चरणकमलं पादुके भक्तिभाजां प्रत्यादेष्टुं किमपि वृजिनं प्रापिता मौलिभागम् देवेन त्वं दशशतदृशादन्तिराजस्य धत्से मूर्ध्निन्यस्ता मुखपटरुचिं मौक्तिकानां प्रभाभिः तव हरिपादुके पृथुलमौक्तिकरत्नभुवः प्रचलदमर्त्यसिन्धुलहरी सह धर्मचराः पदमजरामरं विदधते कथमम्बसतां प्रणतसुरेन्द्रमौलिफलितङ्करणाकिरणाः कपर्दे कस्यापि क्षितिधरपदत्रायिनि तथा मुहुर्गङ्गामण्यां क्षरति तव मुक्तामणिमहः मुदारम्भः कुम्भस्थलमनुकलं सिञ्चति यथा निरालम्बो लम्बोदरकलभशुण्डारचुलकः मुकुन्दपदरक्षिणि प्रगुणदीप्तयस्तावकाः क्षरन्त्यमृतनिर्झरं कमपि मौक्तिकग्रन्थयः मनागपि मनीषिणो यदनुषङ्गिनस्तत्क्षणात् जरामरणदन्तुरं जहति हन्त तापत्रयम् देवश्रीपदलाक्षया तिलकितस्तिष्ठत्युपर्येव ते गौरीपादसरोजयावकधनी मूले समालक्ष्यते इत्थं जल्पति दुर्मदान्मुरभिदः शुद्धान्तचेटीजने प्रायस्त्वं मणिपादुके प्रहसिता मुक्तामयोखच्चलात् रङ्गेश चरणरक्षा सा मे विदधातु शाश्वतीं शुद्धिं यन्मौक्तिकप्रभाभिः श्वेतद्वीपमिव सह्यजाद्वीपम् रङ्गेश चरणरक्षा सा मे विदधातु शाश्वतीं शुद्धिं यन्मौक्तिकप्रभाभिः श्वेतद्वीपमिव सह्यजाद्वीपम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे मुक्तापद्धतिरष्टादशी।